श्रीगुरुभ्यो नमः। सर्वेभ्यः नमस्काराः। अद्यतनीयकक्षायाः आरम्भं कुर्मः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनिपुणम्। सर्वेभ्यः स्वागतम्। ततः परं मातृश्रीः अनुवर्तिष्यति। नमस्काराः सर्वेभ्यः। श्रीगुरुभ्यो नमः। ह्यः उक्तेषु विषयेषु प्रश्नाः सन्ति वा? महोदय। वदन्तु। हरि ओम्। हरि ओम् भगिनि। सन्ति वा प्रश्नाः? महोदय हा, अवगतम्। अवगतं वा? न श्रूयमाणम्। आं महोदय, अवगतम्। अस्तु, तर्हि अग्रे गच्छामः। गच्छामः। ह्यः तावत् तत्र आनुषङ्गिकप्रयोजनानि अस्माभिः दृष्टानि। आनुषङ्गिकप्रयोजनानि तत्र ते सुराः इति प्रथमं यत् प्रयोजनं तद्दृष्टं। ते सुराः हेलयो हेलयो इति वदन्तः पराबभूवुः इत्यंशः अस्माभिः दृष्टः। तत्र दोषत्रयं वर्तते, इत्युक्तौ अपभ्रंशत्रयं वर्तते। प्रथमं तावत् हेहै प्रयोगे हैहयोः इत्यनेन प्लुतः प्रकृतिभावश्च तत्र न कृतः असुरैः इति कृत्वा पराबभूवुः। एवं द्वितीयं तावत् सर्वस्य द्वे इत्यनेन पदस्य द्वित्वे कर्तव्ये वाक्यस्य द्वित्वं कृतं हे अलयः इति, सः एकः दोषः। अपि च हे अरयः इति रत्वे प्रयोक्तव्ये लत्वं प्रयुक्तम् इति तृतीयः दोषः इति कृत्वा एवम् अपशब्दप्रयोगात् असुराः पराबभूवुः इत्यस्मात् पराजयः मा भूत् इत्यध्येयं व्याकरणम् इति अस्माभिः दृष्टमासीत्। तत्र तदुत्तरं तावत् दुष्टशब्दः इति द्वितीयं प्रयोजनं वर्तते। ते सुराः इत्येतदनन्तरं दुष्टशब्दः इति प्रयोजनं वर्तते। तत् प्रयोजनम् अग्रे पश्यामः। तदेकं लङ्घनं कृत्वा अग्रे गच्छामः। तत्र तृतीयं तावत् यदधीतम् इति आनुषङ्गिकप्रयोजनं वर्तते। यदधीतमभिज्ञातं निगदेनैव शब्द्यते अग्नाविव शुष्केन्धो न तज्ज्वलति कर्हिचित् इति। इत्युक्तौ अनग्नाविव शुष्कैन्धो न तज्ज्वलति कर्हिचित् इति आनुषङ्गिकं प्रयोजनम्। अत्र तावत् किमुच्यते इति चेत् शुष्कं यदिन्धनं वर्तते, यस्य ज्ञानेन किञ्चित् प्रयोजनं वर्तते, तादृशं ज्ञानं तादृशं किञ्चिदेव अध्ययनं कर्तव्यम् इति। यस्य ज्ञानेन किञ्चित् प्रयोजनं नास्ति तत् ज्ञात्वापि न किमपि प्रयोजनम् इति। यथा ज्ञानं वर्तते, तेन ज्ञानेन किञ्चित् प्रयोजनं नास्ति इत्युक्तौ तद् ज्ञानं तेन ज्ञानेन प्रयोजनं किञ्चित् नास्ति इति। यथा शुष्कम् इन्धनम् अग्नौ संस्थापयामश्चेदपि यदि तन्न ज्वलति, तेन शुष्केन इन्धनेन किञ्चित् प्रयोजनं नास्ति इति कृत्वा तद्
तस्य सत्त्वेपि तन्निरर्थकं भवति। तद्वत् ज्ञानं कथं ज्ञातव्यम् अस्माभिः शब्दाः इत्युक्तौ तादृशशब्दज्ञानेन किञ्चित् प्रयोजनं स्यात्, तादृशं ज्ञातव्यं, तादृशं ज्ञानम् अस्माभिः प्राप्तव्यम् इति अत्र उच्यते। यदधीतम् अविज्ञातं निगदेनैव शब्द्यते अनग्नाविव शुष्केन्धो न तज्ज्वलति कर्हिचित् इति। तस्मात् अनर्थकम् इत्युक्तौ अनर्थकं किञ्चित् ज्ञानं न प्राप्त, यदि तेन किञ्चित् प्रयोजनं नास्ति तद् अनर्थकम् इत्येव। तस्मात् अनर्थकं किञ्चित् अनर्थकस्य किञ्चित् विषयस्य ज्ञानेन प्रयोजनं नास्ति इति कृत्वा अनर्थकं ज्ञानं मा भूत् इत्यध्येयं व्याकरणम्। अनर्थकस्य ज्ञानं मा भूत् इति शब्दानाम् अनुशासनम् अत्र क्रियते इति शब्दानुशासनस्य आनुषङ्गिकम् इदं प्रयोजनम् उच्यते। मातृश्री हाँ पेज् संख्यां वदन्ति वा? हाँ 32 आचार्य PDF। अग्रे इतोपि अग्रे अग्रे इदं यदधीतम् अविज्ञातं दृश्यमानं खलु? न अधः अधः 32 इतोपि अधः इदम् अवगतं वा? हरि ओम्। आं महोदय अवगतम्। सर्वेभ्यः दृश्यते खलु? अस्माकं स्क्रीन् दृश्यते खलु? दृश्यते महोदय। दृश्यते, अस्तु अस्तु। तस्मात् अनर्थकं मा अधिजिगीष्महि इत्यध्येयं व्याकरणम् इति। तत्र अधि उपसर्गपूर्वक इङध्येने इति धातोः लुङ्लकारे अधिगीष्महि इति रूपम्। अध्ययनं मा प्राप्नुमः इति धिया अध्येयं व्याकरणम् इत्युक्तम्। प्रदीपं पठामि। अज्ञातमिति अविदित सुबादि संस्कारात् अर्थ अपरिज्ञानाद्वा। कथम् अज्ञानम् इति चेत् अविदित सुबादि संस्कारत्वात् इत्युक्तौ मया पूर्वम् उक्तमासीत् सुबन्तं तिङन्तम् एव पदम् इत्युच्यते इति। तादृशं सुबादि संस्कारः यस्मै न ज्ञातः, अपि च तेन शब्देन यः अर्थः शब्दं जानाति सः, परन्तु तेन शब्देन कः अर्थः उच्यमानः इत्यर्थः अर्थपरिज्ञानं नास्ति इति कृत्वा केवलं पाठमात्रेण किञ्चित् प्रयोजनं नास्ति। तस्मात् तादृशं केवलं शब्दं यदि वयं जानीमः तादृशशब्दज्ञानेन किञ्चित् प्रयोजनं नास्ति इति कृत्वा तादृशशब्देन यः अर्थः उच्यमानः तादृशस्य अर्थस्य अधिगमार्थम् अध्येयं व्याकरणम् इत्युक्तम्। निगदेनेति पाठमात्रेण, केवलं शब्दस्य पाठमात्रेण शब्दज्ञानं वर्तते तस्मै, परन्तु किं नास्ति, शब्दार्थज्ञानं नास्ति इत्यस्मात् शब्दार्थज्ञानार्थम् अध्येयं व्याकरणम् इति। यथा न तज्ज्वलति इति निष्फलं भवति। यथा शुष्कम् इन्धनं, शुष्कं चेदपि यदि अग्नौ संस्थापयामः तर्हि अग्निसंपर्केऽपि तन्न यदि ज्वलति तर्हि तेन शुष्केन इन्धनेन किञ्चित् प्रयोजनं नास्ति। तद्वत् यदि केवलं शब्दं जानीमः तर्हि तद्वदेव स्यात्। अतः सम्यक् अर्थसहितशब्दज्ञानार्थम् अध्येयं व्याकरणम् इत्युच्यते। अनर्थकमिति निष्प्रयोजनम् इत्यर्थः इति प्रदीपः। अवगतम्? आं महोदय। अस्तु, अग्रे गच्छामः। अग्रिमं तावत्
आनुषङ्गिकं प्रयोजनं यस्तु प्रयुङ्क्ते इति। यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान्यथावद् व्यवहारकाले सोऽनन्तमाप्नोति जयं परत्र वाग्योगवित् दुष्यति चापशब्दैः इति यदधीतम् इत्यनेन उच्यते। यत् किञ्चिदस्माभिः तत्र शब्दः अस्माभिः यः प्रयुज्यते शब्दप्रयोगकाले अयं शब्दः अस्मिन्नेव प्रयोक्तव्यः, अस्मिन् अर्थे प्रयोगः कर्तव्यः इति यः जानाति, व्यवहारकाले यः जानाति सः एव व्यवहारकुशलः इत्युच्यते। यथा तत्र अश्वशब्दः वर्तते। अश्वशब्दः यदि प्राणिविशेषे अस्माभिः प्रयुज्यते तर्हि सः शब्दः असाधुः। अश्व इति यः शब्दः वर्तते सः अकारोत्तरवर्ति सकारोत्तरवर्ति वकारोत्तरवर्त्यकारवान् यः अश्वशब्दः, न अश्वशब्दः, अश्वशब्दः यः वर्तते सः अर्थवान् एव। कीदृशम् अर्थं सः बोधयति इत्युक्तौ धनाभावविशेषम् अर्थं बोधयति अश्वशब्दः। यदि सः अश्वशब्दः अस्माभिः प्राणिविशेषे अर्थे प्रयुज्यते तर्हि सः असाधुरेव। यदि धनाभावे अर्थे प्रयुज्यते अश्वशब्दः तर्हि साधुः। तस्मात् यः प्रयोगकाले अर्थं ज्ञात्वा यस्मिन् अर्थे सः शब्दः प्रयोगः, तस्य शब्दस्य प्रयोगः कर्तव्यः, तस्मिन्नेव अर्थे यदि सः समीचीन अर्थयुक्तं शब्दं प्रयुङ्क्ते तर्हि सः शब्दः असाधुः। तमेव शब्दम् अन्यत्र यदि अन्यस्मिन् अर्थे प्रयोगं करोति तर्हि सः शब्दः असाधुः। एवं प्रयोगकाले अस्मिन् अर्थे अयं शब्दः अत्र प्रयोक्तव्यः इति यः जानाति सः वाग्योगवित् भवति। सः वाग्योगवित् अपशब्दप्रयोगं न करोति इत्यर्थः। तस्मात् प्रयोगं मा कुर्मः इत्यध्येयं व्याकरणम् इत्युच्यते। अपभ्रंशाः न प्रयोक्तव्याः इत्यध्येयं व्याकरणम् इत्यस्मात् शब्दानुशासनं कर्तव्यम् इति। तर्हि वाग्योगवित् कः भवति? वाग्योगवित् कः भवति इत्युक्तौ प्रकृतिप्रत्ययविभागपुरस्सरं यः शब्दान् सम्यक् जानाति, अपि च अयं शब्दः अस्मिन्नेव अर्थे प्रयोक्तव्यः इति यः सम्यक् जानाति सः वाग्योगवित् भवति। सः अनन्तमाप्नोति, अन्यत्र जयञ्च प्राप्नोति इति उच्यते। कः जयं प्राप्नोति इति चेत् वाग्योगविदेव। कुत एतत्? किमर्थं वाग्योगवित् एव जयं प्राप्नोति इत्युक्तौ यः हि शब्दान् जानाति सः एव अपशब्दान् अपि जानाति। इत्युक्तौ वाग्योगवित् कथं भवति? प्रकृतिप्रत्ययविभागपुरस्सरं शब्दान् जानाति, अपि च सः शब्दान् जानाति इति कृत्वैव के अपशब्दाः इत्यंशमपि सः एव ज्ञातुं शक्नोति, न अन्ये। यथा तत्र अपि च शब्दानां प्रयोगे, साधुशब्दानां प्रयोगे सः धर्मं प्राप्नोति, अपशब्दानां ज्ञाने अपि च प्रयोगे च सः अधर्मं प्राप्नोति। तत्र उदाहरणमेकं प्रदर्श्यते। श्लैष्मिकद्रव्यम् इति किञ्चित् अभोक्तव्यम्, इत्युक्तौ न भुज्यं तत्। तादृश अभोज्यं यद्वर्तते तस्य सेवनया आरोग्यं नष्टं भवति, तस्य असेवनया च आरोग्यं रक्षितं भवति। यथा तद्वत् प्रकृतेऽपि शब्दानां ज्ञानेन धर्मः उत्पद्यते, अपशब्दानाम् अज्ञानेन, इत्युक्तौ शब्दानाम् अज्ञानेन ये शब्दाः साधुशब्दाः तेषां ज्ञानेन धर्मः उत्पद्यते, तेषाम् अज्ञानेन च अधर्मः
नोत्पद्यते। अपशब्द अज्ञानेन अधर्मः नोत्पद्यते इति कृत्वा शब्दज्ञानं स्यात् इत्यध्येयं व्याकरणं। शब्दानामेव ज्ञानं स्यात्। अथवा लोके अल्पि शब्दाः इति इत्युक्तौ साधवः ये शब्दाः ते अल्पीयाम् इत्युक्तौ अल्पाः वर्तन्ते शब्दाः। अपशब्दाः तावत् बहवः वर्तन्ते। एकस्य शब्दस्य बहवः अपशब्दाः वर्तन्ते इति कृत्वा यः शब्दान् जानाति सः अपशब्दान् अपि जानाति। अपि च शब्दानां प्रयोगे धर्मोत्पत्तिर्भवति। तद्वत् अपशब्दानाम् अप्रयोगे च अधर्मः नोत्पद्यते इत्यस्मात् अध्येयं व्याकरणम् इत्युच्यते। अवगतम्? आम् महोदय। हा, पठामि। वाग्योग यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावद् व्यवहारकाले सोऽनन्तमाप्नोति जयं परत्र वाग्योगवित् दुष्यति च अपशब्दैः। कः वाग्योगवित्? कः दुष्यते अपशब्दैः इति चेत् वाग्योगविदेव। कुत एतत्? कुतः वाग्योगविदेव अपशब्दैः वाग्योगवित् अपशब्दैः दुष्यति? कुतः इति चेत् यः हि शब्दान् जानाति अपशब्दान् असौ जानाति। यथैव हि शब्दज्ञानेन धर्मः एवम् अपशब्दज्ञानेऽपि अधर्मः अथवा अधर्मः उत्पद्यते। तस्मात् अपशब्दज्ञाननिवारणात् अध्येयं व्याकरणम्। अथवा भूयान् अधर्मः प्राप्नोति। कदा इति चेत् भूयांसः अपशब्दाः अल्पीयांसः शब्दाः इति। एकैकस्य शब्दस्य बहवः अपभ्रंशाः। तद्यथा गौरित्यस्य गावी, गोता, गावी, गोणी, गोता, गोपोतलिका इत्येवमादयः अपभ्रंशाः शब्दाः अपभ्रंशयुक्ताः शब्दाः सन्ति। यः वाग्योगवित् तस्य किं शरणम् इत्युक्तौ अज्ञानमेव शरणम् इति। यः अवाग्योगवित् तस्य अज्ञानमेव शरणम्। यः वाग्योगवित् तस्य ज्ञानं शरणम् इत्यर्थः। पङ्क्त्यर्थः स्पष्टो वा? हरि ओम्। श्रूयते? आम् अवगतं भगिनि, अवगतम्। अस्तु। प्रदीपं पठामि। अनेन अभ्युदयहेतुत्वं व्याकरणाध्ययनस्य दर्शयति। अत्र यस्तु प्रयुङ्क्ते इत्यनेन किम् उच्यमानम् इत्युक्तौ व्याकरणाध्ययनस्य अभ्युदयः व्याकरणाध्ययनेन अभ्युदयः कथं भविष्यति इति प्रदर्शयति। विशेष इति स एव शब्दः क्वचिदर्थे क्वचिन्निमित्तेन प्रयुक्तः साधुः अन्यथा तु असाधुः इति। यथा मया अश्वशब्दः उदाहरणत्वेन प्रदर्शितः। अश्वशब्दः साधुशब्द एव, परन्तु धनाभावे अर्थे प्रयुक्तः अश्वशब्दः साधुः न। तत्र स्वम् इत्यस्य धनम् इत्यर्थः, न स्वं, न स्व, अश्व इति। इत्युक्तौ धनस्य अभावः इत्यर्थः। धनस्य अभावे प्रयुक्तः यः अश्वशब्दः सः साधु एव, परन्तु सः एव अश्वशब्दः साधुशब्दः गौः इति गोत्वजातिनिमित्तत्वेन यदि प्रयुज्यते तर्हि असाधु एव। तस्मादुच्यते प्रदीपकारैः स एव शब्दः क्वचिदर्थे केनचिन्निमित्तेन प्रयुक्तः साधुः अन्यथा तु असाधुः। यथा अश्वे अश्वशब्दः
धनाभावनिमित्तकः साधु जातिनिमित्तकः असाधुः इति। इत्युक्तौ अश्वत्वम् इति जातिनिमित्तीकृत्य यदि अश्वशब्दः प्रयुक्तः तर्हि असाधुः, धनाभावनिमित्तकश्चेत् साधुः इति। कवि च गोणी शब्दः साधर्म्यात् प्रयुक्तः साधु इत्युक्तौ साधर्म्यम् इत्यस्मिन् अर्थे प्रयुक्तः गोणी इति शब्दः साधु शब्दः। गोत्वमिति जातिं निमित्तीकृत्य प्रयुक्तः गोणी शब्दः असाधुः इति। तदेव उक्तं गवि च गोणी शब्दः साधर्म्यात् प्रयुक्तः साधुः जातिप्रयुक्तस्तु असाधुः इति। कः इति कः तर्हि वाग्योगवित् इति प्रश्नः पृष्टः खलु। तत्र प्रदीपकारे उच्यते वाग्योगविदः श्रुतत्वदोष कः इति कुतः आक्षेपं करोति इति चेत् वाग्योगविदः श्रुतत्वात् दोषदर्शनात् च प्रश्नः अत्र कृतः इति। पृष्ट्वैव परमतमाशङ्क्य आह वाग्योगविदिति। एवम् अपशब्दज्ञाने अपि इति। यथा श्लैष्मिकद्रव्यसेवनया श्लैष्मिकव्याधि संभवः तद्विपरीतसेवनया इत्युक्तौ तद् असेवनया तन्न यदि तस्य सेवनं यदि न कुर्मः तर्हि तद्विपरीतसेवया आरोग्यं तथा अत्रापि यथोक्तन्यायमिति भावः। इत्युक्तौ शब्दानां ज्ञानेन धर्मः उत्पद्यते, अशब्दज्ञानेन अधर्मः उत्पद्यते इत्यर्थः। भूयांसः अल्पीयांसः इति परमतापेक्षया प्रकर्षः प्रत्ययः। यदि मन्यसे बहवः शब्दाः अल्पाः अशब्दाः अङ्गभूयस्त्वाच्च फलभूयस्त्वमिति। इदानीं तत्र लोके तावत् अल्पाः शब्दाः सन्ति, बहवः अशब्दाः सन्ति इत्यस्मात् इत्युक्तौ एकस्य गौः इति शब्दस्य बहवः इत्युक्तौ अपशब्दाः सन्ति। गावी, गोता, गोपोतलिका इत्यादयः बहवः अशब्दाः सन्ति। तत्र बहवः अशब्दाः सन्ति इत्यस्मात् शब्दस्य ज्ञानेन भूयान् धर्मस्य उत्पत्तिः भवति इति चेत् हरि ओम् श्रूयते खलु? श्रूयते हरि ओम्। श्रूयते। श्रूयते। आम्। इदानीं भवत्याः ध्वनिं सम्यक् न श्रूयते। हरि ओम् हरि ओम् क्षम्यताम्। इदानीं श्रूयमाणमस्ति। आचार्य भवतां वाಯ್स् किमपि न श्रूयमाणं। किमपि पृष्टं वा? हरि ओम्। मम ध्वनिः श्रूयते? श्रूयते श्रूयते। द्वयोः ध्वनिः अपि श्रूयते। अनुवर्तयन्तु मातृश्री, अनुवर्तयन्तु। हरि ओम् हरि ओम्। हरि ओम् महोदय। श्रूयते श्रूयते खलु? मातृश्री, श्रूयते श्रूयते। अस्तु, एतावत्पर्यन्तं श्रुतं खलु उक्तं? सत्यम्। अस्तु, एकवारं कियत्पर्यन्तं कियत्पर्यन्तं श्रुतमिति वक्तुं शक्यते वा अत्र?
नेटवर्क समस्या जाता। गौः इति शब्दस्य अनेके अपशब्दाः सन्ति इति तावत्पर्यन्तम् आगतम्। हा अस्तु हा वदामि। हा तत्र पूर्वमत् यद्यपि साधुशब्दः एकः चेदपि तेन शब्दे तस्य शब्दस्य प्रयोगे अधिकं पुण्यं प्राप्यते। अपि च अपशब्दज्ञानापेक्षया अधिकं पुण्यं प्राप्यते। अल्पाः असाधुशब्दाः अल्पाः इति कृत्वा तेषां ज्ञानेन अधर्मप्राप्तिः न्यूनं भवति इति तु न वक्तव्यं। तन्न वक्तव्यं। कुतः इति चेत् तत्र एकस्यैव शब्दस्य बहवः अपशब्दाः सन्ति इति कृत्वा अपशब्दानामेव आधिक्यं लोके वर्तते इत्यस्मात् तेषां ज्ञानेन अधर्मप्राप्तिरेव अधिकः इत्यस्मात् शब्दज्ञानं भवेत् इत्यस्मात् अध्येयं व्याकरणम् इत्युक्तं। तदेव उक्तं यदि मन्यसे बहवः शब्दाः अल्पे अपशब्दाः अंगभूयस्त्वाच्च फलभूयस्त्वमिति इति यदुच्यते तन्न। यस्मात् भूयांसः अपशब्दाः अल्पीयांसाः शब्दाः सन्ति लोके इति। यद् भवता विपरीतं गृहीतं तन्न। अल्पीयांसाः अपशब्दाः भूयांसः शब्दाः इति तु न वर्तते। अल्पीयांसाः शब्दाः भूयांसः अपशब्दाः सन्ति इति कृत्वा अपशब्दानां ज्ञानेन अधर्मोत्पत्तिः स्यात्। तस्मात् शब्दानां ज्ञानं स्यादित्यध्येयं व्याकरणम् इति। अज्ञानमिति तथा च तिरश्चां ब्रह्महत्यादि फलाभावः इत्युक्तौ यदि अपशब्दानां प्रयोगः स्यात् तर्हि ब्रह्महत्यादिना यः अधर्मः उत्पद्यते तादृशः अधर्मः स्यात् तन्मा भूत् इत्यध्येयं व्याकरणम् इत्युक्तम्। स्पष्टं वा? हरि ओम्। अग्रे तावत् अयं यः उपन्यासः कृतः सः उपन्यासः न समीचीनः खलु इति अस्य उपन्यासस्य उपरि आक्षेपं करोति। ततः श्वः पश्यामः। एकः प्रश्नः। हा तत्र प्रदीपे यत् अन्तिमवाक्यमस्ति तथा च तिरच्चां तत्र विभागः कथं? तथा च तिरश्चां ब्रह्महत्यादि फलाभावः। तर्हि तिरश्चाम् इति एकमेव पदम्। एवं तिरश्चामिति एकमेव पदम्। अस्तु स्पष्टम्। अस्तु। धन्यवादः अनीक। प्रायः सर्वैः अवगतः इति भावयामः पाठः। यः पाठः पाठितः प्रायः सर्वेभ्यः यूट्यूब् मध्ये अवलभ्यते अर्थात् लभ्यते इति भावयामः। इतोपि केचन प्रथमदिनेषु अथवा द्वितीयदिनादारभ्य केचन आगताः ते प्रायः व्यस्ताः सन्ति इति कृत्वा नागताः। यदि भवतां मित्राणि केऽपि सन्ति चेत् तानपि सूचयन्तु कक्षां प्रति समीचीनतया काले आगन्तुं प्रतिदिनं। अतः वयम् अत्र समापयामः मङ्गलश्लोकपुरस्सरम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां
पतञ्जलिं प्राञ्जलिरानतोऽस्मि तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाया परं कर्म विद्यान्याशिल्पनैपुणम्। सर्वेभ्यः धन्यवादः। राम राम च। धन्यवादाः। राम राम। धन्यवादः महोदय।